प्रियं स्वः यत्वा गतः परोक्तस्य मन्या गतवत्या सकल्पमज्ञे तत्त्वपुनस्त्वद्वीवयामसि यत्ते मन्यवरोक्तस्य पृथिवे मनदध्वते आदित्या विश्वे तद्देवा वसवस्तसमाभरन् मेधिनी देवी वसुन्धरास्यद्वासदा देवी वासवे ब्रह्मवर्चतः पितॄणां स्तोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूवरे सदने सत्यायने सीता समुद्रपदे सावित्रे आनो देवे मह्यङ्गे महोधरणे महोदधिष्ठते शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्ने व्यापिने स्तराशितयः वायुमते जलशयने स्वयं धाराज सत्यं गोपरिमेधिने सोपरिदत्तङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभा धनुर्धराय विद्महे सर्वसिद्धिं च धीमहि तन्नो धराः प्रचोदयात् शृण्वन्तु श्रवणामृतस्य गोपा पुण्यामस्य उपशृणोतु वाचं महीं देवीं विष्णुपत्नीमजूर्यां प्रतीचे मेनागुं हविषा यजामः त्रेधा विष्णुरुडगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं पुण्यकुश्लोकं यजमानाय कृण्वतु तत्श्रवणमिति श्रव इच्छमानाः पुण्यकुश्लोकं यजमानाय कृणोतु श्योना पृथिवी भवान्यक्षरान्वेषणे गच्छानः सर्वदप्रधाः अदितिर्देवागन्धर्वमनुष्याः पितरो सर्वभूतानां माता मेधिनी माता महे गायत्री सावित्रे आनो देवे मह्यङ्गे